द्वादशैतानि नामानि यः पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये अभिवसितार्थसिद्ध्यर्थं पूजितो या सुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरणे त्र्यम्बके गौरी नारायणी नमस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय तनो हरि। तदेव लगनं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपतस्ते गृहमस्मरामि। नमस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयभूतिर्ध्रुवानेतिरमतिर्मम। अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। अस्मृते सकलकल्याणं भाजनं यत्र जायते मूर्खं तं जं नित्यं व्रजामि शरणं हरिं। सर्वेष्वारम्भकारेषु त्रयस्त्रिभुवनेश्वर देवादिशून्यसेते ब्रह्मो सहजनादनः विश्वेश्वरं माधवं दण्डे दण्डपाणिं वन्दे काशी गया गङ्गा भवानी मणिगङ्गा। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ओम छोड़ दीजिए पूरा। ओम विनायकम कुरु भानु। हवामहे प्रियणानान्त्वा प्रियभद्रगों हवामहे निधीनान्त्वा निधिभद्रगों हवामहे। वसो मम अहमजानि गर्भधं त्वमजासि गर्भधं माम्बे अम्बिके अम्बालिके नमानयति कशन सस्य स्वतः सुभद्रिकां काम्पीलम्। ॐ भूर्भुवस्सुः श्री गौरै नमो नमः। नमस्करोमि। हरिः ॐ। ब्रह्मा मुरारी त्रिपुरान्धकारी भानु शशि भूमिसुतो बुध गुरु च शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। नमो नमस्ते स्फटिकाप्रभाय सुश्वेतहाराय सुमङ्गलाय सुभासहस्ताय जशासनाय जलाधिनाथाय नमो नमस्ते। ॐ शां सदाशिवाय नमः। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतं समरतनाकल परशुमृगवराभेति हस्तं प्रसन्नं पद्मासीनं समन्तातिस्तुत मम गणे व्याघ्नकृतिं वसानं विश्वादिं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रम्। ॐ शीतले त्वं जगन्माता शीतले त्वं जगद्विदा शीतले त्वं जगद्धात्री शीतलाये नमो नमः।